ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। पुनरेकवारं मन की बात प्रसारणे भवतां सर्वेषां सुबहु स्वागतम्। अस्मिन् समये मन की बात कार्यक्रमस्य एतत् प्रकरणं द्वितीयशतकस्य आरम्भः अस्ति। गतमासे अस्माभिः एतस्य शतकविशेषम् अभिनन्दितम्। भवतः सहभागित्वमेव अस्य कार्यक्रमस्य बृहत्तमं बलं वर्तते। शततमस्य प्रकरणस्य प्रसारणसमये एकप्रकारेण समग्र देशः एकसूत्रे आबद्धः। अस्माकं स्वच्छताकर्मिणः भगिनी भ्रातरः भवन्तु, भिन्नक्षेत्राणां दिग्गजाः वा, मन की बात प्रसारणेन सर्वेषाम् एकत्रीकरणं सम्पादितमस्ति। भवद्भिः यदात्मत्वं स्नेहश्च मन की बात कार्यक्रमस्य कृते प्रदर्शितः तदा पूर्वः भावपूर्णश्चास्ति। यदा मन की बात प्रसारणं प्रसारितं तदा विश्वस्य भिन्नेषु देशेषु विभिन्न कालखण्डेषु कुत्रचित् सायंकालः अन्यत्र च विलम्बित रात्रिः सत्यपि बहुसंख्याषु जनैः शततमं प्रकरणं श्रोतुं समयः व्यवस्थापितः। मया सहस्रशोऽपि अधिक किलोमीटर दूरस्थस्य न्यूजीलैंड देशस्य दृश्यश्रव्याङ्कन पटलमपि दृष्टम्, यस्मिन् शतवर्षीया माता आशीर्वादं कुर्वती अस्ति। मन की बात संदर्भे विदेशेभ्यः अपि जनैः विचाराः प्रकाशिताः। बहुभिः श्रोतृभिः रचनात्मकं विश्लेषणमपि विहितमस्ति। जनैः तथ्यमिदं प्रशंसितमस्ति यत् मन की बात प्रसारणे केवलं देशस्य देशवासिनां च उपलब्धीनामेव चर्चा भवति। अहमस्य आशीर्वादस्य कृते भवतां सर्वेषां कृते पुनः सादरं धन्यवादं व्याहरामि। मम प्रियाः देशवासिनः, विगतेषु दिनेषु अस्माभिः मन की बात प्रसंगे काशी तमिल संगमस्य, सौराष्ट्र तमिल संगमस्य च विषये चर्चा विहिता। किञ्चित् काल पूर्वं वाराणस्यां काशी तेलुगु संगमः अपि सम्पादितः। एक भारतं श्रेष्ठ भारतम् इति भावं सबलीकर्तुम् अन्येकः अद्वितीयः प्रयासः देशे समायोजितः। एष प्रयासः युव संगमः इत्यस्ति। मया चिन्तितं यदस्य विषये कथं न ते एव विस्तरेण पृष्टव्याः ये अनेन द्वितीय प्रयासेन सम्बद्धाः अवर्तन्त। अस्य कृते साम्प्रतं युवद्वयं मया साकं दूरभाषेण सम्बद्धमस्ति। तयोरेकः अरुणाचल प्रदेशस्य ग्यामर न्योकुमः, अन्या च बिहारपुत्री विशाखा सिंहः अस्ति। आगच्छन्तु प्रथमं ग्यामर न्योकुमेन सम्भाषयामः। प्रधानमंत्री: ग्यामर जी नमस्ते। ग्यामर जी: नमस्ते मोदी जी। प्रधानमंत्री: अस्तु ग्यामर महोदय, सर्वप्रथमं त्वहं भवतः विषये ज्ञातुमिच्छामि। ग्यामर जी: मोदी जी, सर्वप्रथमं अहं भवन्तं भारत सर्वकारं च प्रति प्रभूतम् आभारं प्रकाशयामि यत् भवद्भिः बहुमूल्य समयस्य व्ययेन मया सार्धं वार्तालापस्य अवसरः उपस्थापितः। अहम् अरुणाचल प्रदेशस्य राष्ट्रीय प्रौद्योगिकी संस्थाने यान्त्रिकाभियान्त्रिकी पाठ्यक्रमे प्रथम वर्षस्य छात्रः अस्मि। प्रधानमंत्री: भवतः परिवारे पिता इत्यादयः किं कुर्वन्ति? ग्यामर जी: श्रीमन्, मम पिता लघुव्यापारं किञ्चित् कृषिकार्यं च करोति। प्रधानमंत्री: युव संगम विषये कथं ज्ञातवान्? युव संगमे कुत्र कथं च गतवान्? तत्र किं जातम्? ग्यामर जी: मोदी महोदय, युव संगम विषये अस्माकं संस्थया NIT इत्यनया सूचितं। तैः विज्ञापितं यत् भवन्तः अस्मिन् सहभागं कर्तुं पारयन्ति। ततः मया अन्तर्जालमाध्यमेन अन्विष्टम्। अहं ज्ञातवान् यत् एषः अत्युत्तमः कार्यक्रमः वर्तते येनाहम् एक भारतं श्रेष्ठ भारतम् इत्यस्य सन्दर्भे बहु योगदानं कर्तुं पारयामि। तथा च अहं किञ्चित् नूतनाभिज्ञानस्य अवसरम् अवाप्स्यामि। सत्वरमेव अहं जालपुटे नामाङ्कनं कृतवान्। ममानुभवः अतीव सुखदः अत्युत्तमः च अवर्तत। प्रधानमंत्री: भवता किमपि चयनं कर्तव्यम् आसीद् वा? ग्यामर जी: मोदी महोदय, यदा जालपुटम् उद्घाटितं तदा अरुणाचल जनेभ्यः विकल्पद्वयम् आसीत्। प्रथमम् आन्ध्रप्रदेशस्य IIT तिरुपतिः, अन्यश्च राजस्थानस्य केन्द्रीय विश्वविद्यालयः आसीत्। मया केन्द्रीय विश्वविद्यालय राजस्थानस्य कृते प्रथमम्, IIT तिरुपति इत्यस्य कृते द्वितीयम् अधिमानं प्रदत्तम् आसीत्। अहं राजस्थानस्य कृते चितः अभवम्, अतः अहं राजस्थानम् अगच्छम्। प्रधानमंत्री: भवतः राजस्थान यात्रा कथम् अवर्तत? अपि प्रथमवारं राजस्थानं गतः? ग्यामर जी: आम्,
अहं प्रथमवारम् अरुणाचलात् बहिः गतः आसम्। मया राजस्थानस्य सर्वाणि दुर्गाणि केवलं चलचित्रे, दूरभाषयन्त्रे च दृष्टानि आसन्। अतः यदाहं प्रथमवारं तत्र गतवान् तदा ममानुभवः अतीव उत्तमः आसीत्। तत्रत्याः जनाः बहु उत्कृष्टाः आसन्। अस्माभिः साकं तेषां व्यवहारः अतीव आह्लादकरः अवर्तत। अस्माभिः प्रभूतः नूतनानुभवः अवाप्तः। राजस्थानस्य बृहत् सरोवराणां, तत्रत्यानां जनानां, वर्षाजलसङ्ग्रहसदृशेषु च बहुविषयेषु अवगतं, यच्च मया किञ्चिदपि ज्ञातं नासीत्। राजस्थानप्रवासस्य एषः कार्यक्रमः मम कृते अतीव उत्तमः आसीत्। प्रधानमन्त्री, पश्यन्तु, भवतायं बृहत्तमः लाभः अर्जितः। अरुणाचलमपि वीराणां भूमिः अस्ति, राजस्थानमपि च वीरभूमिः वर्तते। राजस्थानस्य बहवो जनाः अस्माकं सेनासु कार्यरताः। अरुणाचलेपि सीमासु ये सैनिकाः सन्ति ते यदापि राजस्थानस्य जनान् मेलिष्यन्ति तदा भवान् अवश्यं तैः सम्भाषेत। यदहं राजस्थानं गतः आसम्, एतादृशः ममानुभवः आसीत्, तर्हि भवतः आत्मीयता तत्क्षणमेव एधिष्यते। साधु, भवता तत्र किञ्चित् सादृश्यमपि अवश्यं लक्षितं भवेत्, येन भवता अनुभूतं यदेतत्तु अरुणाचले अपि तथैव अस्ति। ग्यामर्जी, मोदी महोदय, यदेकं सादृश्यं मया लब्धं तदासीत् देशप्रेम। एक भारतं श्रेष्ठ भारतम् इत्यस्य या दृष्टिः अनुभूतिश्च या मया दृष्टा, यतः अरुणाचलेपि जनाः सगर्वम् अनुभवन्ति यत् ते भारतीयाः सन्ति इति, तथैव राजस्थानेपि जनाः आत्मनः मातृभूमिं प्रति गर्विताः सन्ति। एतद्भावः मया गहनतया अनुभूतः, विशेषतश्च युवजनेषु, यतोहि अहं तत्र बहुभिः युवजनैः साकं व्यवहारं, वार्तालापं च कृतवान्। तत्र यत् साम्यं मया अनुभूतं, यत् तेऽपि भारतं प्रति किमपि कर्तुम् इच्छन्ति, यत् स्वदेशं प्रति तेषां स्नेहोऽस्ति, राज्यद्वयस्य मध्ये बहु साम्यं मया अनुभूतम्। प्रधानमन्त्री, ये मित्राणि तत्र मिलितानि, तैः साकं परिचयः दृढीकृतः, आगत्य विस्मृतवान् वा? ग्यामर्जी, नैव, अस्माभिः परिचयः विस्तारितः। प्रधानमन्त्री, अस्तु, भवान् सामाजिक सञ्चार माध्यमेषु सक्रियः अस्ति वा? ग्यामर्जी, आं मोदी महोदय, अहं सक्रियः अस्मि। प्रधानमन्त्री, तर्हि भवता एकं ब्लॉग इति आभासि विवरणं लिखितव्यम्। भवतः एषः युवसङ्गमस्य अनुभवः कीदृशः आसीत्? भवता कथं तस्मिन् नामाङ्कनं विहितं? राजस्थाने भवतः अनुभवः कथम् आसीत्, येन देशस्य युवानः जानन्तु यत् एक भारतं श्रेष्ठ भारतम् इत्यस्य माहात्म्यं किमस्ति? एषा योजना का अस्ति? युवानः कथमेतस्य लाभं गृहीतुं शक्नुवन्ति? आत्मनः अनुभवस्य सम्पूर्णं विवरणं लिखितव्यम्। एषः आलेखः बहुजनानां कृते पठनोपयोगी भविष्यति। ग्यामर्जी, आम्, अवश्यं करिष्यामि। प्रधानमन्त्री, ग्यामर्जी, भवता सह वार्तालापं कृत्वा आनन्दः अभवत्। भवन्तः युवानः देशस्य उज्ज्वल भविष्यस्य कृते उपयोगिनः सन्ति। एतानि 25 वर्षाणि अतीव महत्वपूर्णानि सन्ति, भवतः जीवनस्य अपि च देशस्य जीवनस्य अपि। तर्हि मदीयाः भूरि भूरि शुभकामनाः सन्ति। धन्यवादः। ग्यामर्जी, धन्यवादः मोदी महोदय, भवतेपि। प्रधानमन्त्री, नमस्ते भ्रातः। सखायाः अरुणाचलजनाः एतावन्तः आत्मत्वपूर्णाः भवन्ति यत् तैः सह वार्तालापेन अहम् अतीवानन्दम् अनुभवामि। युवसङ्गमे ग्यामर महोदयस्य अनुभवः तु अद्भुतः अवर्तत। आगच्छन्तु साम्प्रतं बिहारपुत्र्या विशाखा सिंहेन सम्भाषामहे। प्रधानमन्त्री, विशाखाजी, नमस्कारः। विशाखा, सर्वप्रथमं तु भारतस्य माननीयाय प्रधानमन्त्री महाभागाय मम नमस्कारः। मया सार्धं च सर्वेषां प्रतिभागिनां पक्षतः अपि अत्र भवते बहुशो नमस्कारः। प्रधानमन्त्री, अस्तु विशाखे, प्रथमम् आत्मनः विषये कथयतु, ततः अहं युवसङ्गमस्य विषये अपि ज्ञातुम् इच्छामि। विशाखा, अहं बिहारस्य सासाराम नगरस्य निवासिनी अस्मि। अहम् आत्मनः महाविद्यालयस्य वाट्सएप समूहस्य सन्देशेन प्रथमतया युवसङ्गमस्य विषये ज्ञातवती। ततः मया तस्य विषये अधिकविवरणम् अन्वेषितं यदेतत् किमस्ति इति। तदा मया ज्ञातं यद् एषः प्रधानमन्त्रिणः एक भारतं श्रेष्ठ भारतम् इति योजनान्तर्गतं युवसङ्गमः अस्ति। तदनन्तरम् अहम् आवेदनं कृतवती। आवेदनानन्तरं च अहम् अस्मिन् सहभागार्थम् अतीव उत्साहिता अभवम्। परं यदा अहं तमिलनाडुतः प्रत्यागतवती, तत्र यद् विस्तारः मया अवाप्तः तेन अहम् अद्यापि अतीव गर्विता अस्मि।
यदहम् अस्य कार्यक्रमस्य अंगभूताः सञ्जाता। अहं तस्मिन् कार्यक्रमे सहभागेन अतीव प्रसन्ना अस्मि। हृदयेन च भवते आभारं प्रकाशयामि यत् भवता अस्मादृशानां यूनां कृते एतादृशः अद्भुतकार्यक्रमः नियोजितः, येन वयं भारतस्य विभिन्नानां भागानां संस्कृतिम् अवगन्तुं शक्नुमः। प्रधानमंत्री, विशाखे भवती किं पठति? विशाखा, अहं संगणक विज्ञाने अभियांत्रिकी पाठ्यक्रमस्य द्वितीय वर्षीया छात्रा अस्मि। प्रधानमंत्री, अस्तु विशाखे, कस्मिन् राज्ये गन्तव्यं, कुत्र सम्मिलितव्यम्, एषः निर्णयः कथं विहितः? विशाखा, यदा अहं गूगल माध्यमेन युव संगम विषये अन्वेषणम् आरब्धवती तदा मया ज्ञातं यत् बिहारस्य प्रतिनिधीनां तमिलनाडु प्रतिभागिभिः साकं गमनागमनं सम्पाद्यते। तमिलनाडु राज्यं नाम अस्माकं देशस्य अतीव संस्कृति समृद्धं राज्यमस्ति। यदा अहम् एतत् ज्ञातवती तदा एतेनापि मम निर्णये बहु साहाय्यं जातम्। तदा मया निर्णीतं यन्मया तत्र गन्तुम् आवेदनं पूरयितव्यं न वा इति। अद्य अहं वस्तुतः अतीव गर्विता अनुभवामि यदहम् एतस्मिन् भागं गृहीतवती। अहं च अतीव प्रसन्ना अस्मि। प्रधानमंत्री, भवत्याः एषा प्रथमा तमिलनाडु यात्रा अवर्तत? विशाखा, आम्, अहं प्रथमवारं गतवती। प्रधानमंत्री, अस्तु, यदि भवती किमपि विशेष स्मरणीयं वक्तुम् इच्छति तर्हि किं वदिष्यति? देशस्य युवानः भवतीं शृण्वन्ति। विशाखा, आम्, यदि सम्पूर्णां यात्रामेव विचारयामः तर्हि मम कृते अतीव श्रेयस्करी अवर्तत। प्रत्येकं चरणे अस्माभिः अत्युत्तमा व्यवहाराः अधिगताः। तमिलनाडु राज्यं गत्वा मया सुहृदः प्राप्ताः। तत्रत्या संस्कृतिः आत्मसात् कृता। अहं तत्रत्यान् जनान् मिलितवती, परं तत्र यत् सर्वोत्तमम् आसीत्, यस्य च अवसरः बहुभ्यः न लभ्यते, तदासीत् इसरो भ्रमणम्। वयं तु प्रतिनिधयः आस्म इति कृत्वा अस्माभिः इसरो परिसरं गत्वा अनेन सहैव च द्वितीयः श्रेष्ठावसरः राजभवनं गत्वा तमिलनाडु राज्यपालेन साकं मेलनम् आसीत्। एतदवसरद्वयं मम कृते सर्वथा योग्यमासीत्। अहं च अनुभवामि यदस्याम् अवस्थायां यौवनसमये अस्माकं कृते ईदृशावसरस्य अवाप्तिः असम्भवा स्यात्, या युवसंगमस्य माध्यमेन अधिगता। एषः मम कृते अतीव समीचीनः स्मरणीयश्च अवसरः आसीत्। प्रधानमंत्री, बिहारे भोजनविधिः भिन्नः, तमिलनाडु राज्ये भोजन पद्धतयः च भिन्नाः। विशाखा, एवं? प्रधानमंत्री, अपि तत् सम्पूर्णतया व्यवस्थितं जातम्? विशाखा, यदा वयं तत्र गतवन्तः तदा तमिलनाडु राज्ये तु दक्षिण भारतीयं भोजनं भवति, अतः तत्र गतमात्रेण अस्मभ्यं डोसा, इडली, सांभर, उत्तपम, बड़ा, उपमा इत्यादयः परिवेशिताः। तत्र प्रथममेव यदा अस्माभिः आस्वादितं तदा तत् अत्युत्तमम् अनुभूतम्। तत्रत्यं भोजनम् अतीव आरोग्यकरं भवति। वस्तुतः तस्य स्वादः अपि अत्युत्तमः भवति। स च उत्तरक्षेत्रस्य भोजनापेक्षया अतीव भिन्नः भवति। मया तु तत्रत्यं भोजनं तत्रत्याः जनाश्च अत्युत्तमाः अनुभूताः। प्रधानमंत्री, इदानीं तु तमिलनाडु राज्येपि भवत्याः मित्राणि स्युः? विशाखा, आम् महोदय, वयं तत्र प्रथमं NIT त्रिची इत्यत्र, तदनन्तरं च IIT मद्रास इत्यत्र च स्थितवन्तः। तयोः द्वयोः स्थानयोः छात्रैः सह मम मैत्री सञ्जाता अस्ति। अन्तराले CII इत्यत्र स्वागत समारोहः आसीत्। तत्र समीपस्थानां महाविद्यालयानां बहवः छात्राः अपि आगतवन्तः। वयं तैः छात्रैः सह अपि संवादं कृतवन्तः। तैः साकं मिलित्वा अहम् अतीव प्रसन्ना अभवम्। तेषु बहवः मम मित्राणि अपि सन्ति। तत्रैव च तमिलनाडुतः बिहारम् आगच्छन्तः केचन प्रतिनिधयः अपि मिलितवन्तः। तैः साकमपि अस्माकं वार्तालापः सञ्जातः। अद्यापि वयं परस्परं वार्तालापं कुर्मः, तदा अहम् आह्लादम् अनुभवामि। प्रधानमंत्री, तर्हि विशाखा महोदये, भवती सामाजिक संचार माध्यमेषु एकं ब्लॉग इति विवरणं लिखतु। प्रथमं तु अस्य युवा संगमस्य, ततः एक भारतं श्रेष्ठ भारतम् इत्यस्य, अन्यतश्च तमिलनाडु राज्ये भवत्या यदात्मत्वम् अधिगतं, स्वागतम् आतिथ्यं च प्राप्तं, तमिल जनानां स्नेहः अधिगतः, एतानि सर्वाणि वृत्तानि भवती देशाय कथयतु। अपि भवती लेखिष्यति? विशाखा, आम् अवश्यम्। प्रधानमंत्री, तदा मम पक्षतः भवत्यै भूयस्यः शुभकामनाः, धन्यवादाश्च। विशाखा, अस्तु, बहु धन्यवादाः, नमो नमः। ग्यामर विशाखाभ्यां मम शुभकामनाः। युवा संगमे भवद्भ्यां यत् अधिगतं तत् आजीवनं भवद्भ्यां सहैव तिष्ठतु। एषा एव भवतां सर्वेषां कृते मदीयाः शुभकामनाः सन्ति। सखायः,
भारतस्य शक्तिः एतस्य विविधतायाम् अस्ति। अस्माकं देशे अवलोकनार्थं सुबहु वर्तते। एतद्दृष्ट्वा एव शिक्षा मन्त्रालयेन युवा संगम इति नाम्ना अद्भुतः कश्चन पदक्रमः आरब्धः। अस्य पदक्रमस्य उद्देश्यः लोकानां सम्पर्कवर्धनम् अस्ति। सहैव देशस्य युवभ्यः परस्परं परिचयार्थम् अवसरप्रदानं वर्तते। विभिन्नराज्यानाम् उच्चशिक्षासंस्थानानि एतेन योजितानि सन्ति। युवसङ्गमे युवानः अपरेषां राज्यानां नगराणि ग्रामान् च गच्छन्ति। तत्र विभिन्नैः जनैः सह मेलितुं तेषाम् अवसरः भवति। युवसङ्गमस्य प्रथमे चरणे प्रायः 1200 युवानः देशस्य 22 राज्यानां यात्रां कृतवन्तः। येऽपि युवानः एतस्यां यात्रायां सम्मिलिताः अभवन् ते तादृशानि संस्मरणानि स्वीकृत्य प्रत्यागच्छन्ति यानि आजीवनं तेषां हृदयेषु स्थास्यन्ति। वयं दृष्टवन्तः नैकेषां बृहत्समवायानां मुख्यकार्यकार्याधिकारिणः व्यवसायिनः स्यूतमात्रं स्वीकृत्य भ्रमणकर्तृवत् भारते समयं यापितवन्तः। यदाहम् अन्यदेशानां नेतृभिः सह मिलामि तदा बहुधा तेऽपि कथयन्ति यत् स्वीयायां युवावस्थायां ते भारतभ्रमणार्थम् आगतवन्तः। आस्माकीने भारते ज्ञातुं द्रष्टुं च एतावत् अधिकम् अस्ति यत् ज्ञात्वा भवदीयम् औत्सुक्यं प्रतिवारं वर्धमानम् एव भविष्यति। आशा अस्ति यत् एतान् रोमाञ्चानुभवान् ज्ञात्वा भवन्तः अपि देशस्य विभिन्न भागानां यात्रायै अवश्यं प्रेरिताः भविष्यन्ति। मम प्रियाः देशवासिनः, कतिपयदिनेभ्यः पूर्वम् एव अहं जापानस्य हिरोशिमा नगर्याम् आसम्। तत्र हिरोशिमा पीस् मेमोरियल् म्यूजियम् इति संग्रहालयं गन्तुम् अवसरं प्राप्तवान्। अयं हि कश्चन भावुकः अनुभवः सिद्धः। यदा वयम् इतिहासस्य स्मरणानि सुरक्षितानि कुर्मः तदा इमानि भावी सन्ततीनाम् अत्यन्तं सहायतां कुर्वन्ति। नैकवारं संग्रहालयेषु वयं नूतनाः शिक्षाः प्राप्नुमः। बहुधा वयं ततः विशिष्टं किमपि पठामः। कतिपय दिवसेभ्यः पूर्वम् एव भारते अन्ताराष्ट्रीय संग्रहालय प्रदर्शिन्याः अपि आयोजनम् अनुष्ठितम् आसीत्। एतस्यां प्रदर्शिन्यां विश्वस्य 12 शताधिकानां संग्रहालयानां विशेषताः प्रदर्शिताः। अस्मदीये भारते विभिन्न प्रकारकाः एतादृशाः अनेके संग्रहालयाः सन्ति ये अस्माकम् अतीत सम्बद्धान् विभिन्नान् पक्षान् प्रदर्शयन्ति। यथा गुरुग्रामे कश्चन विशिष्टः संग्रहालयः अस्ति म्यूजियो कैमरा नामधेयः। एतस्मिन् 6,000 वर्षस्य अनन्तरं निर्मितानां 8,000 चलचित्रग्राहक यन्त्राणां संग्रहः अस्ति। तमिलनाडु राज्यस्य म्यूजियम ऑफ पॉसिबिलिटीज इत्येषः संग्रहालयः अस्माकं दिव्यांगजनान् मनसि अवधाय संरचितः अस्ति। मुम्बई महानगरस्य छत्रपति शिवाजी महाराज वास्तु संग्रहालयः तादृशः कश्चन संग्रहालयः अस्ति यस्मिन् 70,000 वस्तूनि संरक्षितानि सन्ति। 10,200 वर्षे स्थापितः इंडियन मेमोरी प्रोजेक्ट इत्येषः प्रकल्पः एक प्रकारेण अध्यन्तर्जालीयः संग्रहालयः अस्ति। एषः विश्वस्य विविध भागेभ्यः प्रेषितानां चित्राणां कथानां च माध्यमेन भारतस्य गौरवशालिनम् इतिहासं योजयितुं प्रवृत्तः अस्ति। विभाजन विभीषिकया सम्बद्धाः स्मृतिः अपि समक्षम् आनेतुं प्रयासः कृतः अस्ति। विगतेषु वर्षेषु अपि अस्माभिः भारते नूतनानां संग्रहालयानां स्मारकानां च निर्माणम् अवलोकितम्। स्वाधीनता संग्रामे आदिवासीनां भगिनी भ्रातॄणां योगदानार्थं समर्पिताः नूतनाः 10 संग्रहालयाः निर्मीयन्ते। कोलकातातः विक्टोरिया स्मारके विप्लवी भारत दृश्यावली स्यात् उत जलियावाला बाग इत्यस्य स्मारकस्य उद्धारकार्यं। देशस्य सर्वेभ्यः पूर्व प्रधानमन्त्रिभ्यः समर्पितः प्रधानमन्त्री संग्रहालयः अपि अद्य नवदिल्ल्याः शोभां वर्धयन् अस्ति। दिल्ल्यामेव राष्ट्रिय समर संग्रहालये अथ च आरक्षि संग्रहालये प्रतिदिनम् अनेके जनाः हुतात्मनः नन्तुम् आगच्छन्ति। ऐतिहासिकै दाण्डी यात्रायै समर्पितं दाण्डी स्मारकं स्यात् उत स्टैच्यू ऑफ यूनिटी इति एकता मूर्तेः संग्रहालयः वा भवतु नाम मया अत्रैव विरामः स्वीकरणीयः, यतो हि देशे संग्रहालयानां सूचिः अत्यन्तं दीर्घा अस्ति। प्रथमवारं च देशस्य सर्वेषां संग्रहालयानां विषये महत्वपूर्ण सूचनाः एकत्रिताः अपि कृताः सन्ति। संग्रहालयः कस्मिन् विषये आधारितः अस्ति, तत्र कीदृशानि वस्तूनि स्थापितानि सन्ति, तत्रत्य सम्पर्क विवरणानि कानि सन्ति, एतानि सर्वाणि अपि विवरणानि अध्यन्तर्जालीयायां विवरणिकायां समाविष्टानि सन्ति।
मदीयः एषः आग्रहः भवतः सर्वान् प्रति अस्ति यत् यदा भवताम् अवसरः स्यात् स्वदेशस्य एतान् संग्रहालयान् अवश्यं द्रष्टुं गच्छन्तु। भवन्तः तत्र आकृष्टानि चित्राणि #म्यूजियम मेमोरीज इत्यत्र प्रसारयितुमपि न विस्मरन्तु। एतेन स्ववैभवशालिन्या संस्कृत्या सह अस्माकं भारतीयानां सम्पृक्तता इतोपि दृढा भविता। मम प्रियाः देशवासिनः, वयं सर्वे कथनमिदं बहुधा श्रुतवन्तः स्याम, पुनः पुनः श्रुतवन्तः स्याम, बिन पानी सब सून इति। विना जलं जीवने संकटः तु भवत्येव। व्यक्तीनां देशस्य च विकासः अपि अवरुद्धः भवति। भविष्यस्य एतत् समाह्वानं पश्यताद्य देशस्य प्रत्येकं जनपदे 5-7 सरोवराणां निर्माणं क्रियमाणम् अस्ति। अस्माकम् अमृत सरोवराणि एतदर्थं विशिष्टानि सन्ति, यतो हि एतानि स्वतन्त्रतायाः अमृतकाले निर्मीयन्ते। अथ एतेषु लोकानाम् अमृतप्रयासः युक्तः अस्ति। एतत् ज्ञात्वा भवन्तः प्रसन्ना भविष्यन्ति यत् एतावता 50,000 अमृत सरोवराणां निर्माणमपि जातम्। एषः हि जलसंरक्षण दिशि विशिष्टः कश्चन पदक्रमः अस्ति। सखायः, वयं प्रत्येकस्मिन् ग्रीष्मकाले एवं प्रकारेण एव जलसम्बद्धानां समाह्वानानां चर्चां कुर्मः। अधुनापि वयम् एतं विषयं स्वीकरिष्यामः, परम् ऐषमः चर्चयिष्यामः जल संरक्षण संबद्धानां प्रारब्धानां उद्योगानां विषये। कश्चन नूतनः उद्योगः अस्ति फ्लक्सजेन इत्येषः। एषः नवीनः उद्योगः IoT संवलितेन प्रविधिना जलप्रबन्धनस्य विकल्पान् सूचयति। एषः प्रविधिः जलस्य प्रयोगपद्धतिं सूचयिष्यति, अथ च जलस्य प्रभावी प्रयोगार्थं सहयोगं करिष्यति। इतोपि एकः नूतनोद्योगः अस्ति लिव एंड सेंस इत्येषः। एषः कृत्रिम बुद्धिमत्तायां यन्त्राधिगमे च आधारितः मञ्चः अस्ति। एतस्य साहाय्येन जल वितरणस्य प्रभावी रूपेण निरीक्षणं करिष्यते। अनेन एतदपि ज्ञास्यते यत् कुत्र कियत् जलं व्यर्थं जायमानम् अस्ति। एतस्मिन् क्रमे इतोपि नूतनः उद्योगः अस्ति कुम्भीकागज नामधेयः। दृढः मे विश्वासः यत् कुम्भीकागज इति तादृशः कश्चन विषयः अस्ति यः भवद्भ्यः रोचिष्यते। कुम्भीकागज इत्यनेन नूतनेन उद्योगेन किञ्चन विशिष्टं कार्यम् आरब्धम्। ते जलकुम्भीभिः कागद निर्माणस्य कार्यं कुर्वन्तः सन्ति। अर्थात् यः जलकुम्भीपादपः कदाचित् जलस्रोतोभ्यः समस्याजनकः भवति स्म, तेन एव अधुना कागदानि निर्मीयन्ते। सखायः, केचन युवानः यदि नवाचारेण प्रविधिना च कार्यं कुर्वन्तः सन्ति तर्हि कतिपय युवानः एतादृशाः अपि सन्ति ये समाजं जागरूकं कर्तुं कृतसङ्कल्पाः सन्ति। यथा छत्तीसगढ़स्य बालोद जनपदस्य युवानः सन्ति। अत्रत्यैः युवभिः जलसंरक्षणाय किञ्चन अभियानम् आरब्धमस्ति। एते गृहं गृहं प्रति गत्वा लोकान् जलसंरक्षणाय जागरूकान् कुर्वन्ति। यत्र कुत्रचित् विवाहादि सदृशं किञ्चन आयोजनं भवति, यूनाम् एषः गणः तत्र प्राप्य जलस्य दुरुपयोगम् अवरोद्धुं प्रबोधयति। जलस्य सदुपयोगेन सम्बद्धः कश्चन प्रेरक प्रयासः झारखण्डस्य खूंटी जनपदे अपि प्रचलति। खूंटी जनपदे लोकैः जलसङ्कटस्य निरसनाय बोरीबान्ध इति गोणीबन्धस्य मार्गः प्रकल्पितः। गोणीबन्ध कारणेन तत्र जलम् एकत्रितं भवति, तेन च अत्र शाकादीनि अपि उत्पद्यन्ते। एतेन लोकानाम् आयवृद्धिः अपि भवति, अथ च क्षेत्रस्य अपेक्षाः अपि पूर्णाः जायन्ते। जनसहभागितायाः कश्चन प्रयासः कथं नैकपरिवर्तनानि आनयति इत्येतदर्थं खूंटी स्थलं किञ्चन आकर्षकम् उदाहरणं संवृत्तम्। अहम् अत्रत्य लोकान् अस्मै प्रयासाय नितरां वर्धापयामि। मम प्रियाः देशवासिनः, 65-19 युद्धसमये अस्माकं पूर्व प्रधानमन्त्री लाल बहादुर शास्त्री वर्यः जय जवान जय किसान इति उद्घोषं कृतवान् आसीत्। अनन्तरम् अटलवर्यः एतस्मिन् जय विज्ञान इत्यपि योजितवान्। कतिपय वर्षेभ्यः पूर्वं देशस्य वैज्ञानिकैः सह वार्तां कुर्वता मया जय अनुसन्धान इति विषयः उक्तः आसीत्। मन की बात प्रसारणे अद्य तादृशस्य कस्यचित् जनस्य वार्ता अस्ति। तादृश्याः संस्थायाः वार्ता अस्ति यः जय जवान जय किसान जय विज्ञान जय अनुसन्धान इत्येतेषां चतुर्णामपि बिम्बः अस्ति। एषः सज्जनः अस्ति
महाराष्ट्रस्य श्रीमान् शिवाजी शामराव डोले। शिवाजी डोले महोदयः नासिक जनपदस्य कस्मिंश्चित् लघुग्रामे निवसति। सः निर्धनेन आदिवासी कृषक परिवारेण सम्बद्धः अस्ति। पूर्व सैनिकः चापि अस्ति। सेनायां कार्यरतेन तेन स्वकीयं जीवनं देशाय अर्पितम्। सेवानिवृत्तेः अनन्तरं सः किञ्चित् नूतनं पठितुं निर्णीतवान्। कृषि विषये च प्रमाणपत्रीयं पाठ्यक्रमम् अपि कृतवान्। अर्थात् सः जय जवान् इत्येतस्मात् जय किसान इति दिशं प्रति अग्रेसरः अभवत्। अधुना प्रतिक्षणं तस्य एषः प्रयासः भवति यत् कथं कृषिक्षेत्रे स्वकीयम् अधिकाधिकं योगदानं कुर्यामिति। स्वकीये तस्मिन् अभियाने शिवाजी डोले वर्यः 20 जनानां लघुगणम् एकं कृतवान्। कतिपयान् च पूर्वसैनिकान् अपि तस्मिन् योजितवान्। एतदनन्तरं तदीयेन गणेन वेङ्कटेश्वर कोऑपरेटिव पावर एंड एग्रो प्रोसेसिंग लिमिटेड नाम्ना कस्याश्चित् सहकारी संस्थायाः प्रबन्धनं स्वीयं हस्तगतं कृतम्। एषा सहकारी संस्था तु निष्क्रिया आसीत्, यां पुनरुज्जीवां कर्तुं संकल्पः तैः अभिस्वीकृतः। पश्यता कालेन अद्य वेङ्कटेश्वर कोऑपरेटिव इत्यस्य विस्तारः नैकेषु जनपदेषु अभवत्। अद्य एतद् दलं महाराष्ट्र कर्णाटकयोः कार्यं कुर्वदस्ति। अनेन प्रायः 18,000 जनाः युक्ताः सन्ति, येषु प्रभूत संख्यायाम् अस्माकं भूतपूर्व सैनिकाः अपि वर्तन्ते। नासिकस्य मालेगांव इत्यत्र अस्य गणस्य सदस्याः 500 प्रहेलाधिकायां भूमौ कृषिकार्यं कुर्वन्तः सन्ति। एषः गणः जलसंरक्षणाय नैकेषां सरोवराणां निर्माणे संलग्नः अस्ति। विशिष्टः विषयः एषः अस्ति यत् एतैः जैविक कृषिः दुग्धशाला अपि प्रारब्धा अस्ति। अधुना एतैः उत्पादितानि द्राक्षाफलानि यूरोप क्षेत्राय अपि प्रेष्यन्ते। एतस्य गणस्य ये द्वे प्रमुखे विशेषते स्तः, याभ्यां मम ध्यानम् आकृष्टम्, ते स्तः जय विज्ञान जय अनुसन्धान इति। एतस्य गणसदस्याः प्रविधेः आधुनिक कृषि पद्धतीनां च अधिकाधिकम् उपयोगं कुर्वन्ति। द्वितीया विशेषता एषा यत् ते निर्याताय आवश्यकानां सर्वेषामपि प्रमाणपत्राणां विषये कृतावधानाः सन्ति। सहकारात् समृद्धिः इत्यनया भावनया कार्यं क्रियमाणं गणम् अहम् अभिनन्दामि। एतेन प्रयासेन न केवलं प्रभूत संख्यायां लोकानां शक्तिकरणं जातम्, अपितु आजीविकाभ्यः अनेकानि साधनानि अपि जातानि। अहम् आशासे यत् एषः प्रयासः मन की बात प्रसारणस्य प्रत्येकं श्रोतारं प्रेरयिष्यति। मम प्रियाः देशवासिनः, अद्य मे मासीयः 28तमः दिनाङ्कः महतः स्वातन्त्र्य सैनिकस्य वीर सावरकरस्य जन्मदिवसः अस्ति। तस्य त्यागेन साहसेन दृढनिश्चयेन च सम्बद्धाः कथाः अद्यत्वे अपि अस्मान् सर्वान् प्रेरयन्ति। अहं तद्दिवसं विस्मर्तुं न शक्नोमि यदा अहम् अण्डमानस्य कोष्ठकं गतः आसम्, यत्र वीर सावरकरः कालापानी इति दण्डादेशं यापयति स्म। वीर सावरकरस्य व्यक्तित्वं दृढतोदारतयोः समाहितमासीत्। तस्य निर्भीकाय स्वाभिमानिने च स्वभावाय दासतायाः मानसिकता न मनागपि रोचते स्म। न केवलं स्वातन्त्र्य आन्दोलनस्य कृते, सामाजिक समानतायाः सामाजिक न्यायस्य च कृते वीर सावरकरः यत्किमपि कृतवान् तत् अद्यत्वे अपि स्मर्यते। सखायः कतिपयेभ्यः दिनेभ्यः अनन्तरं जून मासस्य 4थे दिने संत कबीर साहिबस्य जन्मदिवसः अपि अस्ति। संत कबीर साहिबः यं मार्गम् अस्मान् दर्शितवान् सः अद्यत्वे अपि समानरूपेण प्रासंगिकः अस्ति। कबीर साहिबः कथयति स्म, कबीरा कुआं एक है पानी भरे अनेक, बर्तन में ही भेद है पानी सब में एक। अर्थात जलम आदातुं भिन्न प्रकारकाः जनाः कूपं प्रति आगच्छन्ति, परन्तु कूपः कस्यचित् कृते भेदं न करोति, अपितु सर्वेषु पात्रेषु जलं तु समानमेव अस्ति। संत कबीरः समाजं विभज्यमानायाः प्रत्येकमपि कुप्रथायाः विरोधं कृतवान्, समाजं जागरयितुं प्रयतितवान्। अद्य यदा देशः विकास भावस्य संकल्पेन सह अग्रेसरति तदा अस्माभिः संत कबीर वर्यात् प्रेरणाम् आदाय समाजस्य शक्तिकरणाय स्वीयाः प्रयत्नाः इतः परमपि विवर्धनीयाः। मम प्रियाः देशवासिनः, अधुना अहं भवद्भिः सह देशस्य एतादृशस्य महतः व्यक्तित्वस्य विषये चर्चां कर्तुम् उद्यतः अस्मि, यः राजनीतौ चलच्चित्र क्षेत्रे च स्वीय अद्भुत प्रतिभायाः सामर्थ्येन स्थायिनं प्रभावं प्रतिष्ठापितवान्। अस्य महापुरुषस्य नामास्ति एन् टी रामारावः, यं वयं सर्वे NTR इति नाम्ना जानीमः।
अद्य एनटीआर महोदयस्य 100तमं जन्मदिनं वर्तते। स्वीय बहुमुखी प्रतिभायाः बलेन सः न केवलं तेलुगु चलच्चित्रस्य महानायकः अभवत्, अपितु कोटि जनानां हृदयम् अपि विजितवान्। किं भवन्तः जानन्ति यत् सः 300अधिकेषु चलच्चित्रेषु अभिनयं कृतवान्। सः स्वस्य अभिनयस्य प्रभावेण अनेकेषाम् ऐतिहासिकपात्राणां पुनः प्रतिष्ठापनम् अकरोत्। भगवान् श्रीकृष्णः, श्रीरामः तथा च एतादृशीषु अनेकासु भूमिकासु एनटीआर इत्यस्य अभिनयः जनेभ्यः एतावान् रोचते स्म यत् जनाः अद्यापि तं स्मरन्ति। एनटीआरः चलच्चित्र जगता साकमेव राजनीतौ अपि स्वकीयं पृथगेव प्रभावः प्रतिष्ठापितवान् आसीत्। अत्रापि सः जनानां भूरिशः प्रेमाणम् आशीर्वादान् च प्राप्तवान्। देशे विश्वस्मिन् विश्वे च कोटि जनानां हृदयाधिराजाय एनटी रामाराव महोदयाय अहं स्वीयं विनम्र श्रद्धाञ्जलिम् अर्पयामि। मम प्रियाः देशवासिनः, अस्मिन् क्रमे मन की बात प्रसारणे एतदेव। आगामिनि समये अहं कांश्चन नूतनान् विषयान् आदाय आगमिष्यामि। तावत्पर्यन्तं केषुचित् क्षेत्रेषु तापः अधिकं वर्धितः स्यात्, केषुचित् स्थानेषु वर्षा अपि आरभ्येत। प्रत्येकस्मिन् ऋतौ भवता स्वस्य स्वास्थ्यस्य विशेषावधानं संधारणीयम्। वयं जून मासे 21 दिनाङ्के विश्व योग दिवसम् अपि आचरिष्यामः। तदर्थमपि देशे विदेशेषु च सज्जता प्रचलति। एतासां सज्जतानां विषये अपि भवन्तः स्वीयं मनोगतं मन की बात इति लिखित्वा मां प्रेषयन्तः भवन्तु। यदि अन्यस्मिन् विषये काचिदपरा अपि समधिका सूचना प्राप्यते तर्हि तामपि मां वदन्तु। मम प्रयासः मन की बात इत्यस्मिन् अधिकतमान् परामर्शान् आदातुं भविष्यति। पुनरेकवारं भवद्भ्यः सर्वेभ्यः भूरि धन्यवादाः। इतः परं मेलिष्यामः आगामिनि मासे। तावत्पर्यन्तं मह्यं सौप्रस्थानिकं व्याहरन्तु। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।